इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः गणेश हेगडे। आदौ मुख्यवार्ताः। पहलगाम आतंकी आक्रमणस्यालोके भारतेन चीनां नद्याः बगलिहार जलबन्धात् जलप्रवाहः स्थगितः। सर्वोच्च न्यायालयेन ऐषमः वक्फ संशोधन अधिनियमस्य संवैधानिक वैधतायाः सम्बद्धं प्रकरणं मई मासस्य 15 दिनाङ्के अग्रिमश्रवणार्थं सूचीबद्धं कृतमस्ति। इस्राएल मन्त्रिमण्डलेन गाजा प्रदेशे हमास विरुद्धस्य आक्रमणस्य विस्ताराय अनुमोदनं कृतम्। भारतं जापानं च क्षेत्रीय अन्ताराष्ट्रिय सुरक्षास्थितेः चर्चां कुरुतः। अपि च भारतीय ऋतुविज्ञान विभागेन आगामी दिनत्रयपर्यन्तं वायव्य भारते वज्रपातस्य झञ्झावातस्य च नारङ्गवर्णीय सञ्चेतना प्रसारिता। अथ वार्ताः विशदीकृत्य। पहलगाम आतंकवादी आक्रमणस्य पश्चात् पाकिस्तान विरुद्धम् अपरस्मिन् सशक्तपदे भारतेन चीनाब नद्याः बगलिहार जलबन्धेन जलस्य प्रवाहः निरुद्धः वर्तते। आकाशवाण्याः जम्मू संवाददात्रा ज्ञापितं यत् भारतेन सिन्धु नदीभ्यः समीपस्थदेशं प्रति एकबिन्दुरपि जलं गन्तुं नानुमन्यते इति निर्णयम् अनुसृत्य बगलिहार जलबन्धात् पाकिस्तानं प्रति जलप्रवाहः अवरुद्धः वर्तते। भारतेन अधुना झेलम नद्याः किशनगंगा जलबन्धे अपि एतादृशानाम् उपायानां योजना क्रियते। अवधेयमस्ति यत् जम्मू संभागस्य रामबन मण्डले स्थितः बगलिहार जलविद्युत् बन्धः उत्तरकश्मीरे किशनगंगा जलविद्युत् बन्धश्च भारताय जलविमोचन समय नियमनस्य क्षमतां यच्छतः। सर्वोच्च न्यायालयेन ऐषमः वक्फ संशोधन अधिनियमस्य संवैधानिक वैधतायाः सम्बद्धं प्रकरणं मई मासस्य 15 दिनाङ्के अग्रिमश्रवणार्थं सूचीबद्धं कृतमस्ति। अवधेयमस्ति यत् भारतस्य मुख्य न्यायाधीशः संजीव खन्ना, न्यायाधीशः संजय कुमारः, न्यायाधीशः के.वी. विश्वनाथनः इत्येतैः सम्मिलितेन संविधानपीठेन अस्य वक्फ संशोधनस्य संवैधानिक वैधतां विरुध्य कृत याचिकानां समूहस्य श्रवणं क्रियते स्म। श्रवणकाले मुख्य न्यायाधीशः खन्ना अवदत् यत् पीठेन प्रतिशपथपत्रं प्रति बहु गभीरेण नाभिगता। तेनोक्तं यत् सः एतद्विषयम् अग्रिमस्य मुख्य न्यायाधीशस्य न्यायाधीश भूषण रामकृष्ण गवई इत्येतस्य पीठे स्थापयिष्यति, यश्च मई 14 दिनाङ्के कार्यभारं स्वीकुर्यात्। खन्नावर्येण उक्तं यत् सः न्यायाधीश गवई इत्यस्मै विषयप्रवेशाय किञ्चित् समयं दातुम् इच्छति। इस्राएल मन्त्रिमण्डलेन गाजा प्रदेशे हमास विरुद्धस्य आक्रमणस्य विस्ताराय अनुमोदनं कृतम्, यत्र भूमौ अधिग्रहणं, हमासस्य सहायता नियन्त्रणम् अवरुध्य करिष्यमाण प्रयत्नाः च अन्तर्भवन्ति। अमेरिकी राष्ट्रपति ट्रम्पस्य आगामि सप्ताहे भ्रमणानन्तरम् आक्रमणम् आरभ्यते। अत्रान्तरे युद्धविरामस्य बन्धक विमोचनस्य च वार्ताः निरन्तरं भविष्यन्ति। रक्षामन्त्री राजनाथसिंहः सम्प्रति नवदिल्लीनगरे स्वस्य जापानदेशस्य समकक्षीयेन जनरल नकाटानी इत्यनेन सह द्विपक्षीय समागमं करोति। श्री राजनाथसिंहः स्वस्य उद्घाटनभाषणे पहलगाम आतंकवादी आक्रमणस्यालोके भारतेन सह एकस्वरेण दृढाभिव्यक्तये जापान सर्वकाराय धन्यवादं दत्तवान्। भारत जापान रक्षा सम्बन्धस्य सुदृढीकरणाय जनरल नकाटानी इत्यस्य अपार योगदानस्य च प्रशंसाम् अपि अकरोत्। उभयपक्षः वर्तमान क्षेत्रीय अन्ताराष्ट्रिय सुरक्षास्थितेः विषये विचाराणाम् आदानप्रदानं कुर्वन् अस्ति। द्विपक्षीय रक्षासहकार्यम् अधिकं गभीरं कर्तुं च उपायान् चर्चयति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते।
सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूस् ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। रशिया राष्ट्रपतिः व्लादिमीर पुटिनः अद्य प्रधानमन्त्रिणा नरेन्द्र मोदिना सह वार्तालापं कृत्वा भारतस्य पहलगाम इत्यत्र आतङ्कवादीनाम् आक्रमणस्य कठोरनिन्दां कृतवान्। दूरभाषेण वार्तालापकाले राष्ट्रपतिना पुटिनेन निर्दोषाणां प्राणहानिविषये गभीराः शोकसंवेदनाः प्रकटिताः तथा आतङ्कवादविरुद्धयुद्धे भारतस्य पूर्णसमर्थनं च प्रकटितम्। सः जघन्यस्य आक्रमणस्य अपराधिनः तेषां समर्थकाः च न्यायालये आनेतव्याः इत्यवोचत्। विदेशमन्त्रालयस्य प्रवक्ता रणधीर जयस्वालः सामाजिकमाध्यमपटले अलिखत् यत् वार्तालापकाले उभौ नेतारौ भारतस्य रष्यादेशस्य च मध्ये विशेषाधिकारयुक्तं सामरिकसहयोगम् अधिकं गभीरं कर्तुं स्वप्रतिबद्धतां पुनरुक्तवन्तौ। प्रधानमन्त्री मोदी 80तमं वार्षिक विजयदिवसमुद्दिश्य राष्ट्रपति पुटिन इत्यस्मै अभिनन्दनं कृतवान् तथा च इतः परं भारते आयोजयिष्यमाण वार्षिक शिखरसम्मेलनाय आमन्त्रितवान्। पहलगाम आतंकी आक्रमणस्यालोके रक्षासचिवः राजेश कुमार सिंहः अद्य प्रधानमन्त्रिणं श्री नरेन्द्र मोदिनं नवदिल्लीनगरस्य तस्य निवासस्थाने सम्पर्कं कृतवान्। ह्यः वायुसेना प्रमुखः एयर चीफ मार्शल अमरप्रीतसिंहः श्रीमोदिना सह मिलितवान् आसीत्। प्रधानमन्त्रिणः एडमिरल दिनेश के त्रिपाठी इति नौसेना प्रमुखस्य तथा भूसेना प्रमुखस्य जनरल उपेन्द्र द्विवेदी इत्याभ्यां सहापि पृथक् पृथक् सभाः अभवन्। द यूनिक आइडेंटिफिकेशन अथॉरिटी ऑफ इंडिया इति भारतीय अद्वितीय परिचय प्राधिकरणेन रविवासरे नवदिल्ली नगरे ऐषमः नीट परीक्षायाः समये आधाराधारित मुख प्रमाणीकरणस्य उपयोगेन अवधारणायाः प्रमाणं सफलतया कृतम्। राष्ट्रीय परीक्षण संस्थायाः राष्ट्रीय सूचना विज्ञान केन्द्रस्य च सहयोगेन कृतस्यास्य उपक्रमस्य उद्देश्यं बृहत् परिमाणेषु परीक्षासु बायोमेट्रिक परिचय सत्यापनस्य आकलनं वर्तते। पहलगाम आतंकवादी आक्रमणस्य विषये कांग्रेस दलस्य नेत्रा अजय रायेण सर्वकारस्य विरुद्धं कथितानाम् आपत्तिजनक टिप्पणीनाम् अनन्तरं भाजपादलम् अद्य कांग्रेस दलं प्रति आरोपाघातम् अकरोत्। नवदिल्ली नगरे संचारमाध्यमान् ज्ञापयन् भाजपादलस्य प्रवक्ता सुधांशु त्रिवेदी अवदत् यत् एकत्र पाकिस्तानदेशः सीमायां युद्धविरामसन्धेरुल्लङ्घनं कुर्वन्नस्ति अथापरत्र कांग्रेस दलस्य एनडीटी गठबन्धनस्य नेतारश्च सेनाम् अभिलक्ष्य वक्तव्यं यच्छन्ति। अगर पाकिस्तान की सेना को लगता है कि उनके इन प्रयासों से भारत की सेना डिमोरलाइज हो सकती है तो मुझे लगता है ठीक उसी भाव से इंडी गठबंधन और कांग्रेस के तमाम नेता अपने बयानों के गोले बरसाते हैं जो भारत की सेना के मनोबल को कम करने के लिए लक्षित होते हैं। केन्द्रीय मार्ग परिवहन राजमार्ग मंत्री नितिन गडकरी अद्य तेलंगाना राज्यस्य सिरपुर कागजनगरे 9,900,300 कोटिरूप्यकाणां बहुविध मार्गपरियोजनानाम् आधारशिलां स्थापितवान् अथ बहुविध परियोजनानि राष्ट्राय समर्पितवान्। अस्मिन् अवसरे वदन् श्री गडकरी राज्ये मार्गसञ्चारसंरचनानां सुदृढीकरणाय केन्द्रस्य प्रतिबद्धतां पुनः पुष्टिं कृतवान्। आने वाले समय में कम से कम 3-4 साल में 2 लाख करोड़ रुपए के काम हम तेलंगाना में करने वाले हैं और मेरा विश्वास है ये काम होने के बाद तेलंगाना की तस्वीर बदल जाएगी। भारतीय ऋतुविज्ञान विभागेन आगामी दिनत्रयपर्यन्तं वायुव्य भारते वज्रपातस्य झञ्झावातस्य च नारंगवर्णीय संचेतना प्रसारिता। विभागेन गुरुवासरपर्यन्तम् ओडिशा पश्चिमबंग झारखण्डयोः उपरि वज्रपातः विद्युत्वायुः झञ्झावातश्च भविष्यतीति पूर्वानुमानं कृतम्। आईपीएल क्रिकेट क्रीडायाम् अद्य सायंकाले सनराइजर्स हैदराबाद दलं दिल्ली कैपिटल्स दलेन सह क्रीडिष्यति। क्रीडैषा सायं 7:30 आरप्स्यते।
ह्यः धर्मशालायाः हिमाचल प्रदेश क्रिकेट संघस्य क्रीडाङ्गणे पंजाब किंग्स दलेन लखनऊ सुपर जायंट्स इति दलं 37 धावनाङ्कैः पराभूतम् इति वार्ताः।